वातरम प्रतीत प्रवेश काकुस्थो हरिजनक्षत्रपरे प्रतः यस्ते यतिविदैत्यारीन श्रोतं व्यपनिष्यति वैदे व्यवादयत् ततः कपिशार्दूलस्वामि संदर्शनोत्सुकः आरोह गिरिश्रेष्ठं वरिष्ठमरिवर्धनः तुङ्गपद्मकदुष्टाभिर्नीलाभिर्वनराजभिः सोत्तरीयमिवाम्भोधैः शृङ्गान्तरविलम्बिभिः प्रेत्या दिवाकरकरशुभैः शुभैः उन्मिषन्तविवोद्धूतैर्लोचनैरिव धातुभिः तोजैर्निष्ठुनैर्मन्त्रैः प्रतीतिमिव सर्वतः प्रकीतिमिव विस्पृष्टैः नानाप्रश्रवणस्वरैः देवदारिविरक्तैर्ऊर्ध्वबाहुमिव स्थितं प्रतापचन्द्रघोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानशरद्वनैः वेदभर्मार्तोद्भूमैः कूटुन्तमिव केचकैः विश्वसुप्तमिवामर्षाद्धोरीराशीविषोत्तमैः नीहारकटगम्भीरैर्ध्यायुक्तमिव गह्वरैः मेघपादिनिभपादैः प्रक्रान्तमिव सर्वतः निर्भमानमिवाकाशे शिखरैरक्रमशालिभिः कूढश्च बहुधा कीर्णैः शोभिनं बहुकम्परैः शालकालास्वकर्णैश्च वंशैश्च भगवर्भृतम् लतापितानिर्मितैः पुष्पवद्भिरणकृतं नानामृगगणाकीर्णं धादृश्यन्तभूषितं बहुप्रश्रवणोपेतं शिलासन्दयसङ्कटं पदरडिजक्टकं दर्वकिन्नरोरगसेवितं लतापादवसंहारं सिंहाद्रिष्टकं दरव्याघ्रसिद्धसमाकीर्णं स्वादमूलफलोदकं तमाद्रोह हनुमान् पर्वतं प्लवगोत्तमः रामदर्शनशीघ्रेण प्रदर्शनाभिचोदितः तेन पादतलाक्रान्तारण्येषु सघोषः समशीर्यं चिराश्चूर्णीकृतस्ततः समासतामात्सतमारुह्य शैलेन्द्रं व्यवर्तितमहाकविः दक्षिणादुत्तरं प्राप्तयन् लवनात्मसः अनिरुह्य ततो वीरः पर्वतं पवनात्मजः ततरसागरं भीमं वीरोरगनिषेवितं स मारुत युवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तर हरिशाम् सतदा पीडितस्तेन कपिना प्रमदोत्तमः राससहतैर्भूतैः प्रविशन् वसुधातलम् कम्पमानैः शिखरैः पदद्भरविचद्रुमैः तस्योर्वेगोन्मदिता पादपा पुष्पशालिनः निपेतुर्भूतले रुग्णाः शक्रायुरहता इव कन्दोदरसंस्थानां पीडितानां बहुजसां सिंहानां रणतो भीमो नभो भिन्नर्घिदुश्रवे स्रस्तव्यान् विद्धवसनाः व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेदो सकसा धरणीधरात् अतिप्रमाणामरिणो दीप्तदिग्वा महाविशाः निष्पीडितशिरो ग्रीवावेष्टन्तमहाहयाः किन्नरोरङ्गं दर्वचक्षविद्याधरगन्धर दक्षविद्याधरास्तथा पीडितं नगवरं त्यक्त्वा